वातदोष उपक्रम वातस्योपक्रमः स्नेहः स्वेदः संशोधनं मृदु स्वाद्वं ललवणोष्णानि भुज्यान्यभ्यङ्गमर्दनं वेष्टनं त्रासनं सेको मद्यं पैष्टिकगौडिकं स्निग्धोष्णाबस्थयो बस्ति नियमः सुखशीलता दीपनैः पाचनैः सिद्धा स्नेहाश्चानेकयोनयः विशेषान्मेद्य पिशितरसतैलानुवासनम्. If you split this particular shloka, वातस्य उपक्रमः स्नेहः स्वेदः संशोधनं मृदु स्वादु अम्ल लवण उष्णानि भुज्यानि अभ्यङ्गमर्दनं वेष्टनं त्रासनं सेको मद्यं पैष्टिकगौडिकं स्निग्धोष्णाबस्तयो बस्ति नियमः सुखशीलता दीपनैः पाचनैः सिद्धाः स्नेहाः च अनेकयोनयः विशेषात् मेद्य पिशित रस तैल अनुवासनम्. अष्टांग हृदय सूत्रस्थान चैप्टर नंबर 13.